very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past mistakes will not act upon him. Malinemocanam pumsam jalasnanam dine dine sakrit geetamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, from him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Anyai Shastra Vistarai Ya Swayam Padmanabhasya Mukha Padmadvinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice, because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. भारतामृता सर्वस्वं विष्णुवक्त्रद्विनिश्रितं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata emanating from the holy lotus mouth of the Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishado gao dhogda gopalanandana parthavatsa sudhir bhokta dhugdam gitamritam mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of Gita is the milk, and the fortunate devotees of fine theistic knowledge, intellect, are the drinkers and enjoyers of that milk. Ekam Shastram Devaki Putra Geetam Eko Deva Devaki Putra Eva Eko Mantrastasya Namani Yani Karmapi Ekam Tasya Devasya Seva. There need be only one holy scripture, the divine Gita, sung by the Lord Sri Krishna, only one worshipable Lord, Lord Sri Krishna, only one mantra, his holy name, and only one duty, devotional service unto that supreme worshipable Lord Sri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. Start with chapter 1. Hare Krishna. Ji. Om Shri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita Ada Pradhamodhyayaga Arjuna Visada Yogaga Dhritarashtra Uvacha Dharma Kshetre Guru Kshetre Samaveda Yuyutsavaha Mamagaha Pandava Chaiva Kimakurvada Sanjaya Sanjaya Uvacha Drishtva tu Pandavanikam
व्यूढं दुर्योधनस्तदा आचार्यमुखसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमगधीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमताम् अत्र शूरमगे श्वासा भीमार्जुनसमायुधि युयुतानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुसेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेया च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तम नायक मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्चयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तदैव च अन्ये च बहवः शूरा वदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविचारताः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं विदमे देशां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा बाहमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरु वृत्तपितामहः सिंहनादं विनत्योच्चै सङ्गं तस्मौ प्रदाभवान् ततः सङ्गा च वीर्यश्च वनवानः गोमुखाः सहसैवाप्यहन्यन्तः सत्सप्तस्तु मुलोऽभवत् तदस्वेदैर्हयर्युक्ते मगतिष्यन्तने स्थितौ माधवः पाण्डवश्चैव दिव्यौ सङ्गौ प्रदत्मधुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं तत्त्वौ महासङ्गं भीमकर्म मृगोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वास शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकी च पराजितः द्रुपदो द्रौपदेया च सर्वसपृथिवीपते सौभद्रश्च महाबाहुः सङ्गान्तत्मो पृथक् पृथक् सगोसोदार्तराष्ट्राणां हृदयानि व्यधारयते नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कविध्वजः प्रवृत्ते शस्त्रसंवादे तनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यं मिदमाहमहीपते अर्जुन उवाच सेनयोरुपयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतान्निरीक्ष्येऽहं योद्धुं कामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेदेऽत्र समागताः धार्तराष्ट्रान्नस्य दुर्पुत्रे युद्धे प्रियसि कीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुपयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवास पार्थ पश्यैतान्
समवेदान् गुरुनिधि तत्र पश्य स्थितान् पार्थः पितॄनद पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा स्वसुरान् सुकृतश्चैव सेनयोरुपयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विसीतन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुगञ्च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसदे हस्तात् तच्चैव परिदह्यते न शक्नोम्यवस्थातुं प्रमदीम च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न श्रेयोनुपश्यामि हत्वा स्वजनमागवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुगानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तयिमेव स्थिता युद्धे प्राणस्त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वसुरा पौत्रा श्याला सम्पन्निनस्तदा ये दान्न हन्तुमिच्छामि क्नतोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य दासराष्ट्राणक का प्रीति स्यात् जनार्दन पापमेवाश्रयि तस्मान् हत्वैदानाददायिनः तस्मान्नार्हा वयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभो वहत चेदसः कुलक्षयं कृतं दोषं मित्रद्रोहे च पादकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नस्ते कुलं कृष्णम् अधर्मोऽपि भवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रयः स्त्रीषु दुष्टासु वा स्नेय जायते वर्णसङ्ग्रहः संकरो नरकायैव कुलज्ञानां कुलस्य च वदन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेखैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां च जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो पदमगत्पापं कर्तुं व्यवसिता वयं यत्राद्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं सत्यपानयः दार्तराष्ट्राणे हन्युः अन्वेक्ष्येमधरं भवेत् संजय उवाच एवमुक्त्वार्जुना संख्ये रथोपस्थ उपाविशत् विसृज्य सचरं चापं सोगसंविघ्नमानसः ॐ तस्यतिरे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम
प्रथमोऽध्यायः। हरिः ओम् कृष्ण कृष्ण हरे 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 राम राम Hare राम हरे Krishna, हरे Krishna हरे Krishna, कृष्ण Hare Hare Hare, Krishna, Hare Krishna Rama, Krishna, Hare Hare Hare, Rama, Hare Rama, Rama Hare Rama, Rama, Hare Rama Hare, Rama, Rama Hare Hare. Hare Krishna Mataji. Hare Krishna, Sarita Mataji. Yeah, Hare Krishna Mataji. Hare Krishna. Yes. Om Shri Paramatmane Namaha Atha Dvitiyoധ്യായः Sankhya Yogaha Sanjaya Uvacha Tam Tatha Krupaya Vishtam Ashrupurna Kulekshanam Vishidantamidam Vakyam Uvacha Madhusudanaha Shri Bhagavan Uvacha Kutastva Vishame Samupastitam Anaryajushtamasvargyam Akirtikaram क्लैप्यं मास्मगमः पार्थ नैतत्त्वमुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न च त्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा न जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममानुपद्यात् यच्छोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमाव सपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नैमेन जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभा सुख समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टवन्तः अनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशयमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारम् यच्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हान्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि
तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यते मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवद्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यादियुद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणादु परतं वंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखकरं किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा हनन्ताश्च बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपिश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्ध उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व
योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तथा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तथा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितिदिः किं प्रभाषेत किमासीत प्रव्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधर्ममुनिर्युच्यते। यः सर्वत्राभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत मत्परमः वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगस् मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवस्तैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां ह्यानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयुतः शान्तिः अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनोनु विधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि तानि सा पश्यतो मुनेः। अपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति स कामकामी। विहाय कामान् यः सर्वान् पुमां शरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 कृष्णा हरे राम हरे राम कृष्णा राम कृष्णा राम हरे कृष्णा हरे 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 राम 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 हरे हरे। हरे राम हरे राम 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 हरे हरे राम हरे। राम हरे नमः। तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येय श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच
लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्य पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कस्यैषणामपि जातो तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते यस्मिन्निन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्धयेद कर्मणः यज्ञाता कर्मणो अन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्ग समाचर सह यज्ञाः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोऽस्तिष्ठ कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेय परमवाप्स्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रधायेभ्यो यो भुङ्क्ते तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पञ्चत्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्न सम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदत्र व्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्त्वा ह्याचरन् कर्म परामाप्नोति पूरुषः कर्मण्यैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यत् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तद्देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तवाप्तव्यं वर्त एव च कर्मणि यदीहं न वर्तेयं जातो कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं सङ्गरस्य च कर्ता स्याम् उपहन्यामि मां प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विंस्तां तथा सक्त चिकीर्षलोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिना जोषये सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सञ्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्सन विधो मन्दान् कृत्सन भिन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशे निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावानन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः एतेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्वे नष्टान चेतसः
सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियव्याप्ये रागद्वेषो व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनामिह वैरिणम् धूमेनाव्रियते वह्निः यथादर्शे मलेन च यथोल्बेनावृतो गर्भः तथा दीनेतमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीहेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धे यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थाप्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। सर्वं हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे हरे कृष्ण कृष्ण चतुर्थ्यायः ब्रह्मकर्म समाधियोगः श्रीभगवानुवाच इमं विवस्वदे योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्षागवे अब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदु सकालेन महदा योगो नष्टा परं तपा स एवायं मया तेज्या योगं प्रोक्ता पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतत् उत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे विदितानि जन्मानि तव अर्जुन तान्यहं वेद सर्वाणि न त्वं वेत्ता परं तप अजोऽपि सन् अव्ययात्मा उदानं ईश्वरोऽपि सन् प्रकृतिं स्वाम् अधिष्ठाय सम्भवाप्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानामधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म जय मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन वीतराग भयक्रोध मन्मया माम् उपाश्रिताः बहवो ज्ञानतपसा भूता मद्भवमागताः ये यदा मम प्रपद्यन्ते तां तदैव भजाम्यहं मम वर्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षता कर्मणा सिद्धिं यजन्तामिह देवतः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मा विभागशः तस्य कर्तारम् अभिमां विद्यकर्तारमव्ययं न मां कर्माणि लिप्यन्ति न मे कर्माबले स्पृहा इति मां योऽभिजानाति कर्मभिर्नाबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः गुरु कर्मेव तस्मात् त्वं पूर्वे पूर्वादरं कृतं किं कर्मेकं किं कर्म किम् अकर्मेति कवयोऽप्यत्र विमोहिताः ते कर्म प्रविच्छामि यज्ञात्वा मोक्षसे शुभाद कर्मणो हि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्य कर्मया पश्चेद अकर्मणि च कर्मयाः स बुद्धिमान् मनुष्येषु स युक्ता कृष्ण कर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्धिताः नानाग्निदग्धकर्माणं तमाहु पण्डितबुधाः
त्यक्त्वा कर्मबलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराश्रियत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदश्चालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धो असिद्धो च कृत्याभि न निबध्यते गतसङ्गस्य मुक्तस्य नानावस्थितचेतसः यज्ञायाचरतं कर्म समग्रं प्रविलीयते ब्रह्मार्पणा ब्रह्महवि ब्रह्मज्ञो ब्रह्मणो हुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मा समाधिना देवम् एवापरे यज्ञं योगिना परुपासते ब्रह्मज्ञोमपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीन् इन्द्रियाणीन्य संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणेन्द्रियाकर्माणि प्राणकर्माणि जापरे आत्मसंयम योगाग्नो जुहति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञो योगयज्ञास्तदापरे स्वाध्यायज्ञानयज्ञाश्च तद् यथया संस्थितप्रदाः अपाने जुहति प्राणं प्राणे पानं तदापरे प्राणवानागतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहार प्राणान् प्राणेषु जुह्वति सर्वे वेत्या यज्ञविदो यज्ञक्षविदकल्मषाः यज्ञशिष्टामृता भुजो याति ब्रह्मा सनातनं नायं लोकस्ते यज्ञस्य कुतोऽन्या कुरु सत्तमः एवं बहुविधा यज्ञ विदधा ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाज्ञाद यज्ञादज्ञानयज्ञापरं तपः सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्वेत्ति प्रणिपादेन परिप्रश्नेन सेवया उपदेशन्ति ते ज्ञानं ज्ञानिना तत्त्वदर्शिनः यज्ञात्वा नापरात्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण दृश्यस्यात्मन्यन्यतो मयि अभिचेद असि पापेभ्यो सर्वेभ्यो पापकृत्तमः सर्वज्ञानाप्लवेन वा व्यजनं सन्दरिष्यसि यदेदांसि समिद्धोऽग्निर्भस्माकुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि तस्मात् कुरुतो तदा न हि ज्ञानेन सदृशं पवित्रं इह विद्यते तत्स्वयं योगसंसिद्धा कालेनात्मनि विद्यते श्रद्धवान् लभते ज्ञानं तत्परा संस्थितेन्द्रियः ज्ञानं लब्ध्वा भ्राङ्गे शान्ति अजिरेणाधिगच्छति अज्ञाश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति नापरो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसंचिन्न संशयम् आत्मबन्धन्न कर्माणि निबन्धनति धनज्ञया तस्मात् ज्ञानसम्भूतं हृदस्थं ज्ञानासीनात्मनः तेनं संशयं योगम् आदिष्टोदिष्ट भारत ओम सत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ब्रह्मकर्म समाधि योग नाम चतुर्थोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण राम कृष्ण हरे राम कृष्ण राम राम हरे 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 राम हरे कृष्ण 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 हरे हरे राम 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 हरे राम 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 हरे हरे। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्री भगवानुवाच संन्यासः कर्मयोगः निः श्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्य संन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ते न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तो मयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विश्रुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा
कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलोभन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संग त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संग त्यक्त्वात्मश्रुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी भवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्म फल संयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषा नाशीततामात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परम् तद्बुद्ध्यस्तदात्मानस्तन्निष्ठा स्तपरायणः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शृणि चैव शपाके च पंडिताः सर्वदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रहरिष्यते प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसाक्षात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्म योगयुक्तात्मा सुखमोक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तःसुखोऽन्तरारामस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैधायतात्मानः सर्वभूतहिते रतः कामक्रोध विमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यांश चक्षुश्चैवान्तरे भ्रुवोः प्राणापानो समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छाय क्रोधो य सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सूरिदं सर्वभूतानां ज्ञात्वा मा शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। ओम श्री कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम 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 राम। ओम नमो भगवते वासुदेवाय श्रीकृष्ण परब्रह्मणे नमः। अतः षष्ठमोऽध्यायः
आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न्यः सन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षोर्मुने योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानम् आत्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मानस्तन्यस्तस्य येनात्मैवात्मवाजितः। अनात्मवन्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनाम्। सुहृन्मित्रार्युदासीना मध्यस्तद्वेष्वबन्धुषु। स्वादुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः। एकाकी यतचित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युच्चित्रं नातिनीचं चेलाजिनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः। उपविश्वासने युञ्जात् योगमात्मविशुद्धये। समं कायशिरोग्रीवं धारयन्नचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्च नवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः। मनसंयम्य मचित्तः युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानं योगे नियतमानसः। शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति। नातश्नस्तु योगोऽस्ति न चैकान्तमनस्नतः। न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुनाम्। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनिमयं चित्तम् आत्मन्येवावतिष्ठते। निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवासस्थो नेङ्गते सोमपावृताः। योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं योगसेवया। यत्र चैवात्मनात्मानं पश्यन्यात्मनि तुष्यति। सुखमात्यन्तिकं यद्दत् बुद्धिग्राह्यमतीन्द्रियं। वेत्रि यत्र न चैवायं स्थितश्चलति तत्त्वतः। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः। यस्मिन् तथो न दुःखेन गुरुणापि विचाल्यते। तं विद्या दुःखसंयोग वियोगं योगसंगितं। स निश्चयेन योक्तव्यो योगनिर्विण्णचेतसां। संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः। मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। शनैश्चनैरुपरमे बुद्ध्वा धृति गृहीतया। आत्मसंस्थं मनः कृत्वा न किञ्चिदति चिन्तयेत्।
यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततोस्थतो नियम्यैतादात्मानेव वशं स्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तिरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शः अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि न च मे न प्रणश्यति सर्वभूतस्थितं ये मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपय्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तं साम्येन मधुसूदन एतह्यहं न पश्यामि चञ्चलात्मा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाधी बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयात्मना योगो दुष्पाप इति मे मतिः पश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच आयति श्रद्धयोपेतो योगाश्चलितमानसः अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भय विभ्रष्टं छिन्नाभ्रवमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणः पति एतन्मे संशयं कृष्ण चेतुमर्हन्यशेषतः त्वदन्यः संशयः स्यास्यश्चेत् त्वदन्य संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थनैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणात् कृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदैहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यप्वसोऽपि सः जिज्ञासुरपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः तथो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमन योगो नाम षष्ठमोऽध्यायः हरे कृष्ण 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 हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम राम हरे राम राम राम
ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवान् उवाच मय्या सक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वानेक भूयोऽन्यज ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहंकार इति यम्मे भिन्ना प्रकृतिरष्टता। अपरेयमतस्वन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो येदं धार्यते जगते एतत् योनीनि भूतानि सर्वाणीति पधारय। अहं कृष्णस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यते किंचिदस्ति धनंजय। मयि सर्वमिदं प्रोतं श्रोत्रे मणिगणा इव रसोगमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोगो प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजस्सास्मि विभावसौ जीवनं सर्वभूतेषु तपस्तास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामराग विवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि परतर्षभ। ये चैव सात्विका भावा राजसात् त्वमताश्चये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायां ये तां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रबध्यन्ते नराधमाः मायया अपहृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियोगी ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं। बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवं सर्वमिति महात्मासु दुर्लभः। कामैस्तैर्कृतज्ञाना प्रबध्यन्तेन्म देवताः तं तं नियममास्ताय प्रकृत्या नियता स्वयाग। यो यो यां यां तनुं भक्त श्रद्धानानर्चमुच्यति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहं। स तया श्रद्धया युक्तः तस्याराधनमीहते लभते सततः कामान् इमैव विहितान् विहान्। अन्तवन्तु फलं तेषां तद्भवत्यल्पत् मेधसां देवान् देवयज्ञो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नम् अन्यते माम बुद्धयः परं भावमजानन्तो ममावव्यमनुत्तमम्। नागं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामवजमव्ययम्। वेदागं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छा द्वेषत् समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे
यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणा ते द्वन्द्वमोहित निर्मुक्ता भजन्ते मां दृढव्रताः जरा मरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतानि दैवं मां साधियज्ञं च ये विदुः प्रयाणकाले क्षिपमां ते विदुर्युक्तचेतसः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे सप्तमोऽध्यायः। कृष्ण हरे हरे कृष्णा हरे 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 कृष्णा राम कृष्णा राम कृष्णा राम कृष्णा हरे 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 राम हरे राम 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 हरे राम हरे। हरे हरे राम हरे राम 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 हरे हरे। हरे राम राम हरे हरे कृष्ण ॐ परमात्मने नमः। अथ अष्टमोऽध्याय ब्रह्मयोगो नाम। अर्जुन उवाच किं तद् ब्रह्म किम् अध्यात्मम् किं कर्म पुरुषोत्तमम्। Hare Krishna. हरे कृष्णा। Preeti Bala Mataji. Seems like you have a low network, Mataji. We are not able to hear you. अक्षरं ब्रह्म परं स्वभावो आत्म उच्यते भूतभावो विसर्ग कर्म संगी भूतं चरो भावः पुरुषस्यैव अधिदैवतम् अधियज्ञो देहाराधि। Hare Krishna. Mataji has some network issue. Has dropped down. Hare Krishna Mataji. Mataji has dropped down. Mataji, can we have some other reciter to recite the chapter 8? Okay Mataji, shall I start? Yeah, Mataji. हरे कृष्णा। अष्टम अध्याय। ओम परमात्मने नमः। अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तं धिदेवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदनं प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावो द्रवकरो विसर्ग कर्म संगित्य अधिभूतं क्षरो भाव पुरुषादि देवतम् अधियज्ञो हमेवात्र देहे देहभृतां वर
अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति सम्मद्भावं याति नास्त्यत्र संशयः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तत्रावभावित। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिर्मामे वेश्यस्य संशयम्। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणमनुशासितार मनोरणीयान् समन्युस्मरेद्यः सर्वस्य धातारमचिन्त्य रूप मादित्यवर्णतमस परस्तात्। हरे कृष्णा माता जी। प्रयाण काले मनसा च युक्तो स्मृति माता जी प्लीज। प्रयाण काले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणाम् अवेश्य सम्यक् सतं परं पुरुषम् उपैति दिव्यम्। यद् अक्षरं वेद विदो वन्ति विशन्ति यद्यतयो वीतरागः यदिक्षन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रणे प्रवेक्ष्य सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धन्याधायात्मनः प्राणम् अस्थितो योगधारणम्। ओम इत्येकाक्षरं ब्रह्म व्यहारन् मामनुस्मरन् य प्रयाति त्यजन् देहं स याति परमां गतिम्। अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं दुर्लभ पार्थ नित्ययुक्तस्य योगिनः। मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महान् संसिद्धिं परमां गतः। आमभुवनालोका पुनरावर्तिनो मुक्तु कौन्तेय पुनर्जन्म न विद्यते। सहस्रयुग पर्यन्तम् अहर्यद् ब्रह्मणो विदु रात्रिं सहस्रान्तं देहोरात्रविदो जनाः। अव्यक्तव्यक्त्या सर्वाः प्रभवत्यन्ते हरागमे रात्यागमे प्रलीयन्ते तत्रैव अव्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा प्रलीयते रात्यागमे हरागमे। Janvi Mataji, please continue. Again, Mataji has dropped down. Okay, Mataji. Hare Krishna. Hare Krishna. It's 18 now. अव्यक्तादव्यक्तयः सर्वा प्रभन्त्य हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा प्रलीयते रात्र्यागमे वशपार्थ प्रभवत्य हरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्त्य तत्सनातनं यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति। अव्यक्तोऽक्षर इत्युक्तस्तमाहो परमां गतिं यं प्राप्य न निवर्तन्ते तदा परमं मम। पुरुषः स परः प्रार्थ भक्त्या लभ्यस्त्वनन्यया यस्यानन्तस्थानि भूतानि येन सर्वमिदं ततं।
यत्र काले त्वनावृत्तिमावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जना। धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते। शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्वनावृत्तिमन्यया वर्तते पुनः। नेते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपेति चाद्यम्। ओम तत्सदी श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्म योग नामाष्टमोऽध्याय। हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे हरे कृष्ण हरे राम राम हरे हरे। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मस्यास्या परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवत्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मस्सानि सर्वभूतानि न चाहं तेष्वस्थितः न चामस्सानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। यदाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तदा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवश्यं प्रकृतेर्वशात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षप्रयेत सचराचरम्। हेतुनानेन कौन्तेय जगद्भिः परिवर्तते अवजानान्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमाजानन्तो मम भूतमहेश्वरं। मोघसा मोघाना विचेतसः राक्षसी मासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पाद्दा दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तच्च दृढाव्रताः नमस्यन्तच्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्सामा यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासं शरणं सुहृत् प्रभवं प्रलयस्थानं निदानं बीजमव्ययम् तपाम्याहमहं वर्षं निगृष्टा मृत्युजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन
त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं पादयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गता गतिं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्य देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातच्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं ये मे भक्त्या प्रयच्छति तदहं भक्त्युपकृतम् अस्नामि प्रयतात्मनः यत्करोषि यदस्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः न भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि ते सुदाराचारो भजते मामुनन्यभाक् साधुरेव सा मन्तव्यः सम्यग्व्यावसितो हि सः क्षिप्रं भवति धर्मात्मा सस्वच्छान्ति विगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पादव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तदा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तदा अनित्यमासुकं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानां मत्परायणः ओम सत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः सर्वं कृष्णार्पणमस्तु। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण राम हरे राम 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 हरे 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 राम राम हरे हरे राम राम हरे हरे कृष्ण हरे हरे राम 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 हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे कृष्ण। अध्याय 10। हरे कृष्ण। हरे कृष्णा माता जी। Am I audible, माता जी? Yes, माता जी, clear. शिला प्रभुपाद जी। श्री भगवान का ऐश्वर्य। श्री भगवान उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्ते अहं प्रीयमाणाय वक्ष्यामि हितकाम्यया नामे विदुषुर्गणः प्रभवं अहमादिं च सर्वशः यो मामजं नादिं च वेत्ति लोकमहेश्वरम् असम्मूढः मर्त्येषु सर्वपापैः प्रमुच्यते बुद्धि ज्ञानं सम्मोहः क्षमा सत्यं दमा शमः सुखं दुःखं भवो अभावो भयं चाभयमेव च अहिंसा समता तुष्टि
तपोदानं यशो अयशः भवन्ति भावभूतानां मत्त एव पृथग्विदः महर्षया सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मनसा जाता येषां लोक इमः प्रजः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वत्र प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्वितः मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषाम् अवानुकम्पार्थम् अहं ज्ञानजं तमः नाशयात्मायात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्ततः असितो देवलो व्यासः स्वं चैवं ब्रवीषि मे सर्वमेतद्रतं मन्ये यन्मां वदसि केशव नाहि ते भगवन् व्यक्तिं विदुर्देवानदानवः स्वयं एवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषेण देव्यास्यात्मा विभूतयः याभिर्विभूतिभिर्लोकानां आस्वत्वं व्याप्य तिष्ठसि कथं विद्यामां योगिं त्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्यो असि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथया तृप्तिः शृण्वतो नास्ति मे अमृतम् श्री भगवानुवाच हन्तते कथयिष्यामि दिव्या ह्यात्मा विभूतयः प्राधान्यतः कुरुक्षेष्ठ नास्त्यन्त्यो विस्तरस्य मे अहमात्मा गुणाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्ति नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतसा रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसास्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयम् अश्वत्थ
सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैःषव समश्वानां विद्धि माममृतो भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्वाणामस्मि वासुकिः अनन्तश्चास्मि नागाणां वरुणो यादसामहं पितॄणामर्या चास्मि च संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वेनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शत्राभृतामहं क्षषाणां मकरश्चास्मि स्रोतसामस्मि जाम्यहं जानवी सर्गाणामन्तश्च मध्यं चैवाह अर्जुनम् अध्यात्मविद्यानां वादाः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतोमुखः मृत्युः सर्वहरश्चाहम् उद्वद्वश्च भविष्यताम् कीर्तिः श्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमः बृहत्साम तथा नाम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षेषु शीर्षो अहं ऋतूनां कुसुमाकरः धृतं छलयतामस्मि तेजस्वीनामहं जयो अस्मि व्यवसाय त्वं सात्वं वृष्णीनां वासुदेवस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवस्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यच्च अन्मया भूतं चराचरम् नान्तो अस्ति मम देव्यानां विभूतीनां परन्तप एष तु द्वेषतः प्रोक्तो विभूतेर्विस्तरो मया यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छ त्वं मम तेजो असम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। हरे कृष्ण हरे कृष्ण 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 ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जन। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अतो दशमोऽध्यायः। हरे कृष्णा हरे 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 राम हरे राम हरे राम कृष्ण कृष्ण हरे हरे
Hare Krishna Mataji, please start. Om Tat Sati Paramatmane Namaha. एकोदशोऽध्यायः अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् अध्यात्मसंज्ञितम् यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाप्ययम् एवमेत्यत्यथाथत्वम् आत्मानं परमेश्वरम् द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमम् मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवानुवाच पश्य मे पार्थ रूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसुरुद्रान् अश्विनौ मरुतस्तथा बहुन्यद्रष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयदेवम् अनन्तविश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्याद्भस्यास्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तम् अनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवास्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवास्तव देवते सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माण्डमीशं कमलासनस्थं ऋषीश सर्वानुर्गांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपम् किरीटिनं गदिनं च कृणं च
तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समस्ता दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अभीहित्वां सुरसङ्घा विशन्ति केचित् पिता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घा स्तुवन्ति तां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च सात्या विश्वेश्विनौ मरुतशोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ति त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुद्रष्टाकरालं दृष्ट्वा लोका प्रव्यथास्तास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हिता प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्रः सर्वे सहैवावपनीलासङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वर्माणा विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीना बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभविञ्जलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समृद्धवेगाः लेलीयसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्रः प्रतपन्ति विष्णु आख्याहि मे को भवनाग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिम्। श्री भगवानुवाच
कालोऽस्मि लोकक्षयकृत् प्रबुद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मय्येवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमां यथिष्ठा युद्धस्य जेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सद्गद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्ररुष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घा कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप कायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्तोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वां हनहं प्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न तत्समोऽस्तभ्यधिकः कृतोऽप्य लोकत्रयेऽप्य प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वरुषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच
मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शिनमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन च द्रष्टपूर्वम् न वेदयज्ञाध्ययनेर्न दानै न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यहं नृलोके द्रष्टुं त्वदन्येन पुरप्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिद्रुं ममेदम् वेपेतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासयामास पितामेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच द्रष्टवेदमानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानं न चेज्जया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहम् एवं विधोऽर्जुन ज्ञातु द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ओम श्री तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे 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 राम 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 हरे हरे। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्त उपासते श्रद्धया परयोपेतास्ते मे युक्ततमो मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः।
क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहबाधिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्ते उपासते तेषामहं समुद्धर्त मृत्युसंसारसागरात् भवामि न चिरत्पार्थ मय्यावेशितचेतसाम् मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अथैतद् अपि असक्तोऽसि कर्तुं मद्योगमाश्रितः कर्म सर्वकर्मफलत्यागं तथा कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नोद्विजते लोको लोकान्नोद्विजते यः हर्षामर्षभयद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यक्तः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हर्ष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्य स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसंगः विवर्जितः तुल्यनिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थितः मौनिर्मतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदं यथोक्तं पर्युपासते श्रद्धादानमत्परमा भक्तास्ते अतीव मे प्रियः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु। हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे राम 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 हरे हरे कृष्ण हरे कृष्ण कृष्ण Hare Krishna everyone. Hare Krishna all. Om Namo Bhagavate Vasudevaya. Atha Trayodasho Adhyayah. Arjuna Uvacha. Prakrutim Purusham Chaiva Kshetram Kshetragyameva cha Etad Veditumicchami Jnanam Yeya cha Keshava. Shri Bhagavan Uvacha. Idam Shariram Kaunte Kshetramithyabhidhiyate Etad yo veti tam prahu Kshetragya iti tadvidah. क्षेत्रक्षं चापि मा विद्धि सर्वक्षेत्रेषु भारत क्षेत्र क्षेत्रज्ञयोर्ज्ञानं यतज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन्मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्
ब्रह्मसूत्रपदेश्चैव हेतुमद्भिर्विनिश्चिते महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पश्चेन्द्रियगोचरा इच्छाद्वेषः सुखं दुःखं सङ्घातश्चेतना धृति एतत् क्षेत्रं समासेन सविकारमुदाह्यतम् अमानित्वं दभिं त्वामम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गम् पुत्रदार गृहादिषु नित्यं च समचित्वामि इष्टनिष्टोपपतिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेत्त्विमम् अरति जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञाननिमित्ति प्रोक्तम् अज्ञानं यदतोऽन्यथा येयं यत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादान् पादतत्तं सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञायं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभूतृ च यज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योति तमसः परमच्यते ज्ञायं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठतम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासत मद्भक्त एतद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकाराश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुक्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदस्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः पर य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् यज्ञायते किश्चित् सत्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठतं परमेश्वरं विनश्यत्स्व विनाश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नत्यात्मानात्मानं ततो याति परागतिम्
प्रकृत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यन्ति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत् एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निरगुणत्वात् परमात्मयव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं साक्ष्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशप्रत्येकः कुत्स्नं लोकम् इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम्। ओम तत्सत इति श्रीमद् भगवद्गीतासु उपनिषदसु ब्रह्म विद्याय योगशास्त्रे श्री कृष्ण अर्जुन संवाद हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम राम। राधे कृष्णा माता जी। राधे कृष्णा माता जी, am I audible? Yes, Mataji. Yes. Hare Krishna. ओम श्री कृष्ण परमात्मने नमः। श्रीमद् भगवद गीता अथ चतुर्दशोऽध्यायः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिम् इदोकताः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागताः सर्गे विनोदजायन्ते प्रलयेन व्यदन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयो सम्भवन्ति याः तासां ब्रह्म महद्योनिर् अहं बीजप्रदा सत्त्वं रजस्तमहिति गुणा प्रकृति संभवाः निमग्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशगमनामयम् सुखसङ्गेन पत्नादि ज्ञानसङ्गेन सानक रचोरागात्मकं विद्धि कृष्णासङ्गसमुद्भवम् तन्निमग्नानि कौन्तेय कर्मसङ्गेन देहिनम् तमस्व अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निमग्नानि भारत सत्त्वं सुखे सञ्जयति रजो कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे सञ्जयत् उत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यथा ता विद्यात् विवृतं सत्त्वमित्युदाम् लोभप्रवृत्तिरारम्भः कर्मणाम् असमस्पृहा रसस्येतानि जायन्ते विवृत्ते परदर्शभाम् अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृत्ते कुरु नन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयं यादि देहप्रत् ततोत्तमवितां लोकान् अमलान् प्रतिपद्यते रससि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्यागुः सात्विकं निर्मलं बलं रजसस्तु बलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा सञ्जायते ज्ञानं रससो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानम् एव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसाः नान्यगुणेभ्यः कर्तारं
यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणान् एतान् अधीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखै विमुक्तो अमुक्तमश्नुते। अर्जुन उवाच कैर्लिङ्गे त्रीन् गुणान् एतान् अधीतो भवति प्रभो इमाचार कथं चैतां त्रीन् गुणान् अधिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोघम् एव च पाण्डव न त्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीन उदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त एवं यो वदिष्ठति नेकदे समदुःख सुखस्वस्थः समलोष्टात्म काञ्चनः तुल्य प्रिया प्रियो धीरस् तुल्य निन्दात्म संस्तुतिः मानापमानयो तुल्यो मित्रादिपक्षयोः सर्वारम्भ परित्यागी गुणातीत स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठागम् अमृतस्याप्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोः नाम। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम हरे राम हरे राम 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 हरे हरे राम हरे राम राम हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे राम कृष्ण हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमदः शाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अशद्दोर्ध्वं प्रसृता तस्य शाखा गुणप्रवृत्ता विषयप्रवालाः अदक्षमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न सम्प्रदिष्टा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पतन् तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूतयः तमेव चात्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्कदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्चये गच्छन्त्यमूढा पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तत्तामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यतवाप्नोति यच्चाभ्युत्क्रामतीश्वरः
विक्रामदीश्वरः गृहीत्वैदानि संयादि वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्राणमेव च अधिष्ठाय मनक्षायं विषयानुपसेवते उत्क्रामनन्तस्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानान् पक्ष्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽभ्यकृतात्मानो नैनं पश्यन्त चेतसः यथादित्यगतं तेजो जगद्भाषयदेकिलं यच्चन्द्रमसि यज्जाग्नौ ततेजो विद्धि मामकम् गामाविषयच्च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्त पचाम्यत्रं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मतस्मृतिज्ञानमपोहनं च वेदेक्ष सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके सरक्षाक्षर एव च सरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमपुरुषस्त्वन्य परमात्मेत्युहाकृतः यो लोकत्रयमाविश्य निर्भत्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरात् बीजोत्तमः अतोऽसिं लोके वेदे च प्रथितः पुरुषोत्तमम् यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्स्यक्ष भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे पुरुषोत्तम योगो नाम कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे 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 राम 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 हरे कृष्णा माता जी। हरे कृष्ण माता जी। हरे कृष्ण माता जी। प्लीज स्टार्ट माता जी। हरे कृष्ण। हरे कृष्णा। श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यं क्रोधस्त्यागः शान्तिर्पैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं वीरचापलम् तेजः समाधुति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत
दम्भो दर्पोऽभिमानश्च क्रोधस्पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् देवीं सम्पद्विमोक्षाय निबध्यायासुरीमता मासु च सम्पदं देवीम् अभिजातोऽसि पाण्डव जभूत सर्गो लोकोऽस्मिन् देव आसुर एव च देवो विस्तरसः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनानो विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठन्ते जगताहुरमनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहेतुकम् एतान् दृष्टिं वष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्र कर्माणः शयाय जगतो हिता काममाश्रित्य दुष्पूरन् दम्भमानमदान्विता मोहाद् गृहीत्वा सद्दानान् प्रवर्तन्ते शुचिव्रताः चिन्तां परिमेयां च प्रलयान्तामुपाश्रिता कामोपभोगपरमा एतावदिति निश्चिता आशापाशशतैर्बद्धा कामक्रोधपरायणा ईहन्ते कामभोगार्थम् अन्यान्येनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्यसे मनोरथम् इदमस्ति मदीमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रु हनिष्ये चापरानपि ईश्वरो अहमं भोगी सिद्धो अहम बलान् सुखी आद्योऽभिनवानस्मि पुण्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञान विमोहिताः अनेकचित्तविभ्रान्ता मोहजाल समावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भे नाम नाविधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मा परदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं न द्विषतं क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्त्रमशुभान् आसुरी चैव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यात्वधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेव त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारस्त्रिनिर्भरः आचारत्यात्मनः श्रेयस्ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्मं कर्तुमिहार्हसि। ओम तत्सदिति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे दैवासुर संपद विभाग योगो नाम षोडशोऽध्यायः। ओम
हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे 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 राम राम हरे हरे। हरे कृष्ण माता जी। हरे कृष्ण। हरे कृष्ण। ओम श्री परमात्मने नमः। अतः सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यश्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः तस्याः स्निग्धा स्थिरा हृद्या आहाराः सात्विकप्रियाः कट्वां ललवनत्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येश्च दुःखशोकमयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विधिद्रष्टो युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्धमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिहा प्रोक्तं राजसं चलमध्रुवम्। मूढग्राहीणात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदाहृतं। दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम्। ॐ तत्सदिति निर्देशो ब्राह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपःक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां। तदित्यनभिसन्धाय फलं यज्ञतपःक्रियाः
दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च तदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तदा शब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव तदर्दीयं तदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो न हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे राम राम हरे हरे ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीताम् अथ अष्टादशोऽध्यायः। मोक्ष Hare Krishna Mataji. Please unmute yourself. Hare Krishna. Hare Krishna Mataji. ओके माताजी। Hare Krishna. ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीताम् अथ अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणां त्याज्यं दोषवतित्येः कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमं त्यागो हि पुरुषौ व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यापितु कर्माणि सङ्गं त्यक्त्वा बलानि च कर्तव्यानिति मे पार्थ निश्चितं मदमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागं बलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्टय कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देह पृथा शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तथा कर्तां करणं च पृथक्विदं विविधाश्च पृथक् श्रेष्ठा दैवं चैवात्र पञ्चमं शरीर वाङ् मनोभिर्यत् कर्म पराप्रते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य एतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहं कृतो भावो
बुद्धिर्यस्य न लिप्यते अत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदनां करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रेष्यते गुणसंख्याने यदवत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णस्पदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्वार्थवतल्पञ्च तत्तामसमुदाकृतं नियतं सङ्गरहितं हरकाद्वेषतकृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साकङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसमुदाकृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत् तामसमुच्यते मुक्तसङ्को पाति धृत्युत्साहसमन्वितः सिद्धयोर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेप्सुर्लुप्तो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्त प्राकृतः स्तब्ध चटो नैष्कृतिकोलसः विषादि दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं त्रुते चैव गुणतस्त्रिविधं शृणु प्रेष्यमाणमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भये भये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं सा कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसीम् अधर्मं धर्ममिति याम् अन्यते तमसावृतां सर्वार्थान् विपरीतां च बुद्धिः सा पार्थ तामसीम् तृतीयया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या तृतीयः सा पार्थ सात्विकीं यया तु धर्मात्मार्थान् तृतीया धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षीं तृतीयः सा पार्थ राजसीं यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा तृतीयः सा पार्थ तामसीं सुखं द्विविधानि त्रिविधं शृणु मे भरतर्षभाम् अभ्यासात् रमते यत्र दुःखान्तं च निगच्छति यत्ततक्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्ततक्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्या प्रमादोत्तं तत्तामसमुदाकृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेपि स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां सूत्राणं च परन्तपं कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः समोत्तमस्तपःशौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावच्च छात्रं कर्म स्वभावजम् कृषिघोरस्य वाणिज्यं वैश्यं कर्म स्वभावजं परिचर्यात्मकं कर्म सूत्रस्यापि स्वभावजं स्वे स्वे कर्मण्यप्रतं संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तत् शृणु
यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमप्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मो स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्वावृताः असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं ज्ञानस्य या परां बुद्ध्या विसुत्तया युक्तो धृत्यात्मानं नियम्य च सप्तादीन् विषयां त्यक्त्वा रागाद्वेषौ वियुक्तस्य च विविक्तसेवि लक्ष्मासि यतवाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मम शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परम् भक्त्या मामपि जानाति यावान् यच्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मत्व्यपाश्रयः मत्प्रसादतवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत्त्वम् अहङ्कारं न श्रूयसि विना काङ्क्षसि यदयङ्कारमाश्रित्य न योऽस्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणां कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तते ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति प्रमायन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदक्षेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नातपस्काय न भक्ताय कदाचन नासासु सृष्टे वास्यं न च मां योऽप्यसूयते य इमं परं गुह्यं मद्भक्तेष्वपि दास्यति भक्तिं मयि परां कृत्वा मामे वैश्यस्य संशयः न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृत्तमः पविता न च मे तस्माम् अन्यः प्रियतरो भुविम् अत्येषते चय इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तसुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसां कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादं मयाच्युतं स्थितोऽस्मि कथसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य
पार्थस्य च महात्मनः संवादमिमम श्रौषम् अद्भुतं रूप अर्शनम् व्यासप्रसादश्रुत्वाम् अनेतत् मुख्यतमं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुम् तत्स संस्मृत्य रूपमत्यद्भुतम् अरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम ॐ तस्यदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Krishna Hare Hare Rama Rama Hare everybody. Hare Krishna everybody. Thank you very much for participating in this chanting. This chanting of Bhagavad Gita is highly auspicious, not auspicious, highly auspicious. And the glorification of chanting of Bhagavad Gita is given in so many literatures, so many literatures. In fact, it is said in the benefit of chanting is unlimited. There is one place it is said, if you chant all the 18 chapters, you get perfection, you get Vaikuntha. If you chant 9 chapters, it is equal to Godana, equivalent to also 1000 Ashwamedha Yajna. If you chant 6 chapters, it is equivalent to lifelong taking bath in Ganga. If you chant 3 chapters, it is equivalent to Soma Yajna. Okay? You get immortal life. If you chant 1 chapter, by that itself you get Rudra Loka. Okay? If you chant half chapter, you get human life for crores of years. If you chant 1 shloka, you get Swargaloka, 1 shloka only. If you do repeatedly study Bhagavad Gita, you get Vaikuntha. Okay? If you chant Gita at the end of life, you get Vaikuntha. Okay? So much benefit people have given in different. Actually, there is Gita Mahatma, which we read always, by Shankaracharya. There is also Gita Mahatma and Padma Purana, where for every chapter so much benefit of reading it there. So you read not 1, all of you read 18 chapters. Nice thing to do on Ekadashi. We should do more tapasya, and we're lucky the Ekadashi has come on Sunday, so all of you could easily participate. And 2 announcements I have. Number 1 announcement is that we have a yatra coming up, Mangalore Yatra. I think if I can just show you the posters, it will be useful. You can connect. So I'm inviting all of you to join us for the Janmashtami function. Those who are from Mangalore, you don't need any arrangement. You can easily come. If you have your own relatives in Mangalore, you don't need any arrangement. You can come and join in the festival. And this is, you can see the festival, Krishna Janmashtami, 18th, 19th, 20. This is the routine. You can see on the left-hand side, we have from Mangalarti every day we will attend. And then you will, after attending Mangalarti, you will go for Yatra. You'll go for, say, seeing some holy places. Then after that, at the same time here, children competition will happen. And then after that, you take little rest. You have Nagar Sankirtan in the evening. Then Janmashtami celebration start, where there is Abhisheka, Kirtan, everything for 3 days. How nice it will be. And 3rd day is Srila Prabhupada Acharya Vyas Puja.
So Janmashtami function in the evening will be similar. Abhisheka will be for the Acharya now and the Kirtan. So, and you will hear about our Atul Krishna Prabhu, no? He is also coming to give you everyday nice association. Take advantage of that opportunity. Okay. Also, those people who have been helping us, we are very grateful. In fact, a miracle has happened. People have generously contributed and construction is going full swing now. I think within 1 year, we will finish the construction. But still, you want to participate, you can become fortunate, and it's very good to do any dana on Ekadashi. You can start from small Annadana, which is 500 or any amount you want. You can do for Janmashtami also, you can do Seva, Jhulan Seva, or you can sponsor Abhisheka Kalasha for Janmashtami. That helps us to. You also get sponsored Kalasha. We will send you after Abhisheka that Kalasha and Prasadam we send to you. But also the whole function as a huge cost is recovered by these things. We have membership of ISKCON. Those who are not done, they can do. Some people can do Dharmakarta Seva, Dharmadhikari Seva. And also now we have opened more Sevas. We have the altar. Now you can, somebody wants to sponsor the altar. Somebody wants to sponsor the whole temple hall or the exterior. You can do that. And next is, we have also started now steel. That's the cost I am paying now for ton of steel. Cement, we can sponsor any number of bags. We are written 400. Brick Seva, many people are already doing. Prabhupada altar is coming up now. We want to make a beautiful Prabhupada Acharya altar. As people enter, first thing they will see the Acharya altar. You can sponsor that. It's a very made of carving. And you can also sponsor guest room. So in a year, 30 days will be, you can use that. It will be kept for you. So this is, we have kept a nominal amount. And DTs for the Lord. The kitchen is coming up. We have 3 kitchens. This kitchen is directly where the Lord's Bhoga is cooked. So you can sponsor. Okay? So the opportunities are also there. Thank you. Thank you for joining us. Hare Krishna. Yes, Janvi Mataji, would you like to conclude? Yes, Prabhuji. Hare Krishna, Dandavat Pranam. Thank you all dear devotees for joining, chanting, listening beautifully Bhagavad Gita Shloka on auspicious day. Thank you Netra Mataji, Prerna Mataji, and especially thank you Prabhuji for giving us this platform for chanting, listening Bhagavad Gita Shloka on auspicious day. Dandavat Pranam Prabhuji. Hare Krishna everyone. Hare Krishna. Hare Krishna. Okay, thank you everybody. Please keep chanting. Now we have also done a survey. Those people who did not participate, please participate in the survey. We are giving a concession now. Those people who are chanting 16 rounds can straight away go to Bhakti Shastri. Other rules like tea, coffee, they can cover later. So with this batch, we are giving a concession. We have already 200 people doing Bhakti Shastri. We are wanting to have 1,000 people. So those who want can join. And I think the survey form has come to all of you. Please participate. Okay? These are the sevas I have put. Okay. Anybody has any question, any clarification for the Yatra to Mangalore? October, we are having Yatra to Jagannath Puri. We have already booked your rooms. Very good rooms. And August, it is Yatra to Mangalore. Janmashtami. Hare Krishna. No question, everybody. Thank you, everybody. Thank you so much. Take care. Keep chanting. Take care. Hare Krishna. We are having big Harinam. We will try to put it live. Okay? Hare